வணக்கம். நாம இப்போ மகாகணபதி அப்படின்னு சொல்லப்படக்கூடிய வல்லப கணபதியை வழிபடக்கூடிய ஒரு எளிய துதியை பார்க்க போறோம். இந்த துதியோட ஒவ்வொரு வரியிலையும் நாம அந்த விநாயகர் என்னை கை கொடுத்து காக்கட்டும் அப்படின்னு கேட்கிறோம். எதிலிருந்து அப்படின்னு கேட்டான்னா, தரித்திரம் அப்படின்னு சொல்லப்படக்கூடிய வறுமையில இருந்து காக்கணும் விநாயகர் அப்படின்னு கேட்கிறோம். நோய் நொடிகள்ல இருந்து காக்கணும் அப்படின்னு ஒரு ஸ்லோகத்துல கேட்கிறோம். வீடு மனை வாங்கணும் அப்படின்னு ஒரு ஸ்லோகத்துல கேட்கிறோம். எனக்கு கல்யாணம் நடக்கணும் அப்படின்னு ஒரு ஸ்லோகத்துல கேட்கிறோம். ஆக மொத்தத்துல இந்த ஒரு ஸ்லோகத்திலேயே விநாயகர் கிட்ட நமக்கு வாழ்க்கையில தேவையான அனைத்து விதமான கோரிக்கைகளையும் நாம வச்சு வணங்குறதுனால நாம நினைத்ததையெல்லாம் கொடுக்கக்கூடிய அதிசக்தி வாய்ந்த துதியாக இது இருக்கு அப்படின்னா அது மிக இல்லை. அந்த அளவுக்கு சக்தி வாய்ந்த துதியை நாம இப்ப கேட்கலாமா? ஓம் க்ஷிபத்மமகரந்தகுலாம்ருதம் தே நித்யம் பஜந்தி திவி யத்சுரசித்தசங்காः ஞாத்வாம்ருதம் ச கணசஸ்த அஹம் பஜாமி ஸ்ரீவல்லபேஷ மம தேஹி கராவலம்பம் ஸ்ரீமாத்ருசூனு மதுனா சரணம் பிரபத்யே தாரித்ர்யதுக்கசமனம் குரு மே கணேஷ மத்சங்கடம் ச சகலம் ஹர விக்னராஜ ஸ்ரீவல்லபேஷ மம தேஹி கராவலம்பம் கங்காதராத்மஜ விநாயக பாலமூர்த்தே व्याधिं जवेन विनिवारय बालचन्द्र विज्ञानदृष्टिमनिशं मयि सन्निधेहि श्रीवल्लभेश मम देहि करावलम्बम् गण्यं मदीय भवनं च विधाय दृष्ट्या मद्दारपुत्रतनयान् सहजांश्च सर्वान् आगत्य चाशु परिपालय शूर्पकर्ण श्रीवल्लभेश मम देहि करावलम्बम् आकारमन्त्रघटितं तव यन्त्रराजम् भक्त्या स्मरामि सततं दिश सम्पदो मे उद्योगसिद्धिमतुलं कवितां च लक्ष्मीं श्रीवल्लभेश मम देहि करावलम्बम् पादादिकेशमखिलं सुधया च पूर्णम् केशाग्निपञ्चकमिदं शिवभूतबीजम् त्वद्रूपवैभवमहो जनना न वेत्ति श्रीवल्लभेश मम देहि करावलम्बम् तापत्रयं मम हरामृत दृष्टिवृष्ट्या पापं व्यपोहय गजानन चापदो मे दुष्टं विधातृ लिखितं परिमार्जयासु श्रीवल्लभेश मम देहि करावलम्बम् ये त्वां विदन्ति शिवकल्पतरुं प्रशस्तं तेभ्यो ददासि कुशलं निखिलार्थलाभं मह्यं तदैव सकलं दिश वक्रतुण्ड श्रीवल्लभेश मम देहि करावलम्बम् नादान्तवेद्यममलं तव पादपद्मं नित्यं भजे विबुध षट्पदसेव्यमानं सत्ताशमाद्यमखिलं दिश मे गणेश श्रीवल्लभेश मम देहि करावलम्बम् मेधामृतेन तव मां स्नपयाशु बालं पापाब्धि पङ्गलुलितं च सहायहीनं वस्त्राधिभूषणधनानि च वाहनादीन् श्रीवल्लभेश मम देहि करावलम्बम् श्रीवल्लभेश दशकं हठयोगसाध्यं हेरम्भते भगवदीश्वर भृङ्गनादं श्रुत्वा निशं श्रुतिविदः कुलयोगिनो ये भूतिप्रदं भुवि जनाः सुधि यो रमन्ताम् इति श्रीवल्लभेशकरावलम्बस्तोत्रं सम्पूर्णम्।